भवन्तः एकैकं वाक्यं कथयन्ति वा? समीचीनं। कः वदति आरम्भे? ओहो, भवान् वदतु। लेखने आपणे अस्ति। उत्तमम्। शिक्षकः विद्यालये अस्ति। समीचीनं। गोपालः ग्रामे अस्ति। फलं वृक्षे अस्ति। उत्तमं। गृहिणी गृहे अस्ति। समीचीनं। देवालयः ग्रामे अस्ति। भवती वदतु। दन्ताः मुखे सन्ति। एकम् अभ्यासं कुर्मः। मम गृहं भारतदेशे अस्ति इति वदामि। भवन्तः भारतदेशे कुत्र अस्ति इति पृच्छन्तु। पृच्छतु। भवतः गृहं कुत्र अस्ति? मम गृहं भारतदेशे अस्ति। भारतदेशे कुत्र अस्ति? भारतदेशे कर्णाटकप्रदेशे अस्ति। कर्णाटकप्रदेशे कुत्र अस्ति? कर्णाटकप्रदेशे बेङ्गळूरुनगरे अस्ति। बेङ्गळूरुनगरे कुत्र अस्ति? बेङ्गळूरुनगरे विद्यारण्यपुरे अस्ति। विद्यारण्यपुरे कुत्र अस्ति? विद्यारण्यपुरे पञ्चम मुख्यमार्गे अस्ति। पञ्चम मुख्यमार्गे कुत्र अस्ति? पञ्चम मुख्यमार्गे दशम उपमार्गे अस्ति। दशम उपमार्गे कुत्र अस्ति? दशम उपमार्गे तृतीय भवने अस्ति। तृतीय भवने कुत्र अस्ति? तत्रैव अस्ति। अब हम एक दृश्य देखेंगे जिसके संभाषण में सप्तमी विभक्ति का रूप है। भगिनी, सारनाथः कुत्र अस्ति? सारनाथः बिहारे अस्ति। बिहारे अस्ति? सत्यं वा? पश्यामि। न, उत्तरप्रदेशे अस्ति। अहो, उत्तरप्रदेशे अस्ति। अहं पञ्चवादने उत्तिष्ठामि। भवान् कदा उत्तिष्ठति? अहं पञ्चवादने उत्तिष्ठामि। भवान् कदा दन्तधावनं करोति? अहं सार्धसप्तवादने दन्तधावनं करोमि। वदतु। अहं सार्धसप्तवादने दन्तधावनं करोमि। भवान् कदा योगासनं करोति? अहं 8 योगासनं करोमि। भवान् कदा विद्यालयं गच्छति? अहं 8 विद्यालयं गच्छामि। भवती कदा विद्यालयं गच्छति? अहं 9 विद्यालयं गच्छामि। समीचीनं। भवती कदा पूजां करोति? अहं 7 पूजां करोमि। इदानीं कदा इति शब्दम् उपयुज्य प्रश्नं पृच्छन्तु। अहम् उत्तरं वदामि। प्रकाशः पृच्छतु। भवान् कदा पूजां करोति? अहं 5 पूजां करोमि। पृच्छतु। भवान् कदा क्रीडति? अहं न क्रीडामि। भवान् कदा उत्तिष्ठति? अहं 4 उत्तिष्ठामि। भवान् कदा उपहारं स्वीकरोति? अहं 7 उपहारं स्वीकरोमि। भवान् कदा महाविद्यालयं गच्छति? अहं 8 विद्यालयं गच्छामि। भवान् कदा योगासनं करोति? अहं 5:30 योगासनं करोमि। अब आप समझ गए होंगे कि कब शब्द के लिए कदा का प्रयोग किया जाता है। अब आप लोग इसके बारे में एक अभ्यास देखें। गोपालः इति एकः बालकः अस्ति। गोपालस्य दिनचरी अत्र अस्ति। इदानीम् अहं चित्रं दर्शयामि, भवन्तः वाक्यं वदन्तु। अस्तु वा? षड्वादने उत्तिष्ठति। वदतु। गोपालः षड्वादने उत्तिष्ठति। समीचीनं। गोपालः सपादषड्वादने दन्तधावनं करोति। उत्तमं। गोपालः सार्धषड्वादने प्राणायामं करोति। वदतु, पुनः वदन्तु। गोपालः सार्धषड्वादने योगासनं करोति। समीचीनं। गोपालः पादोनसप्तवादने स्नानं करोति। न
पादोन अष्टवादनम वदन्तु इदानीं पूर्णवाक्यं वदन्तु गोपालः पादोन अष्टवादने स्नानं करोति उत्तमं समीचीनम् गोपालः सार्ध अष्टवादने अल्पाहारं स्वीकरोति गोपालः नववादने शालां गच्छति इदानीम् अहं प्रश्नं पृच्छामि वदन्तु गोपालः किं करोति वदतु गोपालः सार्धषड्वादने योगाभ्यासं करोति उत्तमं भवान् वदतु किं करोति गोपालः सार्ध अष्टवादने अल्पाहारं स्वीकरोति अल्पाहारं स्वीकरोति पुनः वदतु गोपालः सार्ध अष्टवादने अल्पाहारं स्वीकरोति समीचीनं भवान् वदतु गोपालः नववादने शालां गच्छति गच्छति पुनः वदतु गोपालः नववादने शालां गच्छति उत्तमं समीचीनम् इदानीं वयम् एकं सुभाषितं शृणुमः वज्रादपि कठोराणि वज्रादपि कठोराणि मृदूनि कुसुमादपि वज्रादपि कठोराणि मृदूनि कुसुमादपि लोकोत्तराणां चेतांसि को हि विज्ञातुमर्हति वज्रादपि कठोराणि मृदूनि कुसुमादपि लोकोत्तराणां चेतांसि को हि विज्ञातुमर्हति को हि विज्ञातुमर्हति को हि विज्ञातुमर्हति श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति महापुरुषाः जानन्ति किल महापुरुषाणां चेतांसि मनांसि कदाचित् वज्रादपि कठोराणि भवन्ति कठोरं भवति वज्रादपि कदाचित् कुसुमादपि मृदूनि भवन्ति कुसुमं नाम पुष्पं पुष्पादपि मृदूनि भवन्ति अतः सुभाषितकारः वदति महापुरुषाणां चेतांसि कः ज्ञातुं शक्नोति इति प्रश्नं पृच्छति महापुरुषाणां चेतांसि ज्ञातुमेव न शक्नुमः इति अस्य सुभाषितस्य अर्थः तात्पर्य महापुरुषों का हृदय समय अनुसार वज्र से भी कठोर तथा फूलों से भी कोमल होता है उन लोगों का मन कौन जान सकता है अर्थात कोई भी नहीं गंगातीरे एकः साधुः अस्ति सः सज्जनः सर्वदा परोपकारं करोति दयालुः अपि आसीत् सः यः कोऽपि आगत्य सहायं पृच्छति चेत् सः परोपकारं करोति एकः बालकः आगत्य किमपि पृच्छति तस्य सहायं करोति एकदा सः साधुः स्नानार्थं गंगानदीं गच्छति सः गंगानद्याम् अवतरति स्नानं करोति तदा प्रवाहे एकः वृश्चिकः आगच्छति महान् प्रवाहः अस्ति तदा एकः वृश्चिकः आगच्छति वृश्चिकस्य स्वभावः दंशनं दुष्टस्वभावः सः वृश्चिकः
तत्र तस्य समीपम् आगच्छति। तदा सः साधुः वृश्चिकः रक्षणीयः इति चिन्तयति। सः साधुः वृश्चिकं गृह्णाति। सः वृश्चिकः बहुवारं तस्य हस्तं दशति। एकवारं सः त्यजति, पुनः दशति, पुनः गृह्णाति, दशति। तथापि सः साधुः वृश्चिकं न त्यजति, सम्यक् गृह्णाति, अत्र तटम् आनेतुं प्रयत्नं करोति। सः साधुः वृश्चिकं त्यजति, पुनः चिन्तयति एषः वृश्चिकः रक्षणीयः इति। सः वृश्चिकं पुनः गृह्णाति, सावधानं नदीतटम् आनयति। तत्र एकः पुरुषः सर्वं पश्यन् भवति। साधुं सः किं करोति इति पश्यन् भवति। तदा सः पुरुषः पृच्छति, भोः किमर्थं वृश्चिकं रक्षति, सः दशति किल इति। तदा साधुः वदति, भोः तस्य स्वभावः सः दुष्टस्वभावः, मम स्वभावः परोपकारः। क्षुद्रः जन्तुः सः यथा स्वस्वभावं न त्यजति, तथा अहं मनुष्यः मम स्वस्वभावं कथं त्यजामि इति सः साधुः तं वदति। सज्जनस्य स्वभावः कीदृशः भवति किल? कथायाः अर्थः ज्ञातः खलु? समीचीनं, धन्यवादः, नमो नमः।